श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। मानुषं कृपणं रामं। मानुषं कृपणं रामं। त्यक्त्वा रावणमाश्रय। त्यक्त्वा रावणमाश्रय। मानुषं कृपणं रामं। मानुषं कृपणं रामं। त्यक्त्वा रावणमाश्रय। त्यक्त्वा रावणमाश्रय। दिव्याङ्गरागा वैदेही। दिव्याङ्गरागा वैदेही। दिव्याभरणभूषिता। दिव्याभरणभूषिता। दिव्याङ्गरागा वैदेही। दिव्याङ्गरागा वैदेही। दिव्याभरणभूषिता। दिव्याभरणभूषिता। मानुषं कृपणं रामं त्यक्त्वा रावणमाश्रय। दिव्याङ्गरागा वैदेही दिव्याभरणभूषिता। अद्य प्रभृति सर्वेषां। अद्य प्रभृति सर्वेषां। लोकानामीश्वरी भव। लोकानामीश्वरी भव। अद्य प्रभृति सर्वेषां। अद्य प्रभृति सर्वेषां। लोकानामीश्वरी भव। लोकानामीश्वरी भव। अग्ने स्वाहा यथा देवी। अग्ने स्वाहा यथा देवी। शचीवेन्द्रस्य शोभने। शचीवेन्द्रस्य शोभने। अग्ने स्वाहा यथा देवी। अग्ने स्वाहा यथा देवी। शचीवेन्द्रस्य शोभने। शचीवेन्द्रस्य शोभने। अद्य प्रभृति सर्वेषां लोकानामीश्वरी भव। अग्ने स्वाहा यथा देवी शचीवेन्द्रस्य शोभने। किं ते रामेण वैदेही। किं ते रामेण वैदेही। कृपणेन गतायुषा। कृपणेन गतायुषा। किं ते रामेण वैदेही। किं ते रामेण वैदेही। कृपणेन गतायुषा। कृपणेन गतायुषा। एतदुक्तं च मे वाक्यम्। एतदुक्तं च मे वाक्यम्। यदि त्वं न करिष्यसि। यदि त्वं न करिष्यसि। एतदुक्तं च मे वाक्यम्। एतदुक्तं च मे वाक्यम्। यदि त्वं न करिष्यसि। यदि त्वं न करिष्यसि। किं ते रामेण वैदेही कृपणेन गतायुषा। एतदुक्तं च मे वाक्यम् यदि त्वं न करिष्यसि। अस्मिन् मुहूर्ते सर्वास्त्वां। अस्मिन् मुहूर्ते सर्वास्त्वां। भक्षयिष्यामहे वयम्। भक्षयिष्यामहे वयम्। अस्मिन् मुहूर्ते सर्वास्त्वां। अस्मिन् मुहूर्ते सर्वास्त्वां। भक्षयिष्यामहे वयम्। भक्षयिष्यामहे वयम्। अन्या तु विकटा नाम। अन्या तु विकटा नाम। लम्बमानपयोधरा। लम्बमानपयोधरा। अन्या तु विकटा नाम। अन्या तु विकटा नाम। लम्बमानपयोधरा। लम्बमानपयोधरा। अस्मिन् मुहूर्ते सर्वास्त्वां भक्षयिष्यामहे वयम्। अन्या तु विकटा नाम लम्बमानपयोधरा। अब्रवीत् कुपिता सीताम्। अब्रवीत् कुपिता सीताम्। मुष्टिमुद्यम्य गर्जति। मुष्टिमुद्यम्य गर्जति। अब्रवीत् कुपिता सीताम्। अब्रवीत् कुपिता सीताम्। मुष्टिमुद्यम्य गर्जति। मुष्टिमुद्यम्य गर्जति। बहून्यप्रियरूपाणि। बहून्यप्रियरूपाणि। वचनानि सुदुर्मते। वचनानि सुदुर्मते। बहून्यप्रियरूपाणि। बहून्यप्रियरूपाणि। वचनानि सुदुर्मते। वचनानि सुदुर्मते। अब्रवीत् कुपिता सीता मुष्टिमुद्यम्य गर्जति। बहून्यप्रियरूपाणि वचनानि सुदुर्मते। अनुक्रोशान् मृदुत्वा च। अनुक्रोशान् मृदुत्वा च। सोढानि तव मैथिली। सोढानि तव मैथिली। अनुक्रोशान् मृदुत्वा च। अनुक्रोशान् मृदुत्वा च। सोढानि तव मैथिली। सोढानि तव मैथिली। न च न कुरुषे वाक्यम्। न च न कुरुषे वाक्यम्। हितं कालपुरःसरम्। हितं कालपुरःसरम्। न च न कुरुषे वाक्यम्। न च न कुरुषे वाक्यम्। हितं कालपुरःसरम्। हितं कालपुरःसरम्। अनुक्रोशान् मृदुत्वा च सोढानि तव मैथिली। न च न कुरुषे वाक्यम् हितं कालपुरःसरम्। आनीतासि समुद्रस्य। आनीतासि समुद्रस्य। पारमन्ये दुरासदम्। पारमन्ये दुरासदम्। आनीतासि समुद्रस्य। आनीतासि समुद्रस्य। पारमन्ये दुरासदम्। पारमन्ये दुरासदम्। रावणान्तःपुरं घोरम्। रावणान्तःपुरं घोरम्। प्रविष्टा चासि मैथिली। प्रविष्टा चासि मैथिली। रावणान्तःपुरं घोरम्। रावणान्तःपुरं घोरम्। प्रविष्टा चासि मैथिली। प्रविष्टा चासि मैथिली। आनीतासि समुद्रस्य पारमन्ये दुरासदम्। रावणान्तःपुरं घोरम् प्रविष्टा चासि मैथिली। रावणस्य गृहे रुद्धाम्। रावणस्य गृहे रुद्धाम्। अस्माभिस्तु सुरक्षिताम्। अस्माभिस्तु सुरक्षिताम्। रावणस्य गृहे रुद्धाम्। रावणस्य गृहे रुद्धाम्। अस्माभिस्तु सुरक्षिताम्। अस्माभिस्तु सुरक्षिताम्। न त्वां शक्तः परित्रातुम्। न त्वां शक्तः परित्रातुम्। अपि साक्षात् पुरन्दरः। अपि साक्षात् पुरन्दरः। न त्वां शक्तः परित्रातुम्। न त्वां शक्तः परित्रातुम्। अपि साक्षात् पुरन्दरः। अपि साक्षात् पुरन्दरः। रावणस्य गृहे रुद्धाम् अस्माभिस्तु सुरक्षिताम्। न त्वां शक्तः परित्रातुम् अपि साक्षात् पुरन्दरः। कुरुष्व हितवादिन्या। कुरुष्व हितवादिन्या। वचनं मम मैथिली। वचनं मम मैथिली। कुरुष्व हितवादिन्या। कुरुष्व हितवादिन्या। वचनं मम मैथिली। वचनं मम मैथिली। अलम् अश्रुप्रपातेन। अलम् अश्रुप्रपातेन। त्यज शोकमनर्थकम्। त्यज शोकमनर्थकम्। अलम् अश्रुप्रपातेन। अलम् अश्रुप्रपातेन। त्यज शोकमनर्थकम्। त्यज शोकमनर्थकम्। कुरुष्व हितवादिन्या वचनं मम मैथिली। अलम् अश्रुप्रपातेन त्यज शोकमनर्थकम्। भज प्रीतिं प्रहर्षं च। भज प्रीतिं प्रहर्षं च। त्यजैतां नित्यदैन्यताम्। त्यजैतां नित्यदैन्यताम्। भज प्रीतिं प्रहर्षं च। भज प्रीतिं प्रहर्षं च। त्यजैतां नित्यदैन्यताम्। त्यजैतां नित्यदैन्यताम्। सीते राक्षसराजेन। सीते राक्षसराजेन। सह क्रीडयथा सुखम्। सह क्रीडयथा सुखम्। सीते राक्षसराजेन। सीते राक्षसराजेन। सह क्रीडयथा सुखम्। सह क्रीडयथा सुखम्। भज प्रीतिं प्रहर्षं च त्यजैतां नित्यदैन्यताम्। सीते राक्षसराजेन सह क्रीडयथा सुखम्। जानासि हि यथा भीरु। जानासि हि यथा भीरु। स्त्रीणां यौवनमध्रुवम्। स्त्रीणां यौवनमध्रुवम्। जानासि हि यथा भीरु। जानासि हि यथा भीरु। स्त्रीणां यौवनमध्रुवम्। स्त्रीणां यौवनमध्रुवम्। यावन्न ते व्यतिक्रामेत्। यावन्न ते व्यतिक्रामेत्। ग्रामे। तावत् सुखमवाप्नुहि। तावत् सुखमवाप्नुहि। यावन्न ते व्यतिक्रामेत्। यावन्न ते व्यतिक्रामेत्। तावत् सुखमवाप्नुहि। तावत् सुखमवाप्नुहि। जानासि हि यथा भीरु स्त्रीणां यौवनमध्रुवम्। यावन्न ते व्यतिक्रामेत् तावत् सुखमवाप्नुहि। उद्यानानि च रम्याणि। उद्यानानि च रम्याणि। पर्वतोपवनानि च। पर्वतोपवनानि च। उद्यानानि च रम्याणि। उद्यानानि च रम्याणि। पर्वतोपवनानि च। पर्वतोपवनानि च। सह राक्षसराजेन। सह राक्षसराजेन। चरत्वं मदिरेक्षणे। चरत्वं मदिरेक्षणे। सह राक्षसराजेन। सह राक्षसराजेन। चरत्वं मदिरेक्षणे। चरत्वं मदिरेक्षणे। उद्यानानि च रम्याणि पर्वतोपवनानि च। सह राक्षसराजेन चरत्वं मदिरेक्षणे। स्त्रीसहस्राणि ते सप्त। स्त्रीसहस्राणि ते सप्त। वशे स्थास्यन्ति सुन्दरी। वशे स्थास्यन्ति सुन्दरी। स्त्रीसहस्राणि ते सप्त। स्त्रीसहस्राणि ते सप्त। वशे स्थास्यन्ति सुन्दरी। वशे स्थास्यन्ति सुन्दरी। रावणं भज भर्तारं। रावणं भज भर्तारं। भर्तारं सर्वरक्षसां। भर्तारं सर्वरक्षसां। रावणं भज भर्तारं। रावणं भज भर्तारं। भर्तारं सर्वरक्षसां। भर्तारं सर्वरक्षसां। स्त्रीसहस्राणि ते सप्त। वशे स्थास्यन्ति सुन्दरी। रावणं भज भर्तारं। भर्तारं सर्वरक्षसाम्। उत्पाट्य वा ते हृदयम्। उत्पाट्य वा ते हृदयम्। भक्षयिष्यामि मैथिली। भक्षयिष्यामि मैथिली। उत्पाट्य वा ते हृदयम्। उत्पाट्य वा ते हृदयम्। भक्षयिष्यामि मैथिली। भक्षयिष्यामि मैथिली। यदि मे व्याहृतं वाक्यम्। यदि मे व्याहृतं वाक्यम्। न यथावत् करिष्यसि। न यथावत् करिष्यसि। यदि मे व्याहृतं वाक्यम्। यदि मे व्याहृतं वाक्यम्। न यथावत् करिष्यसि। न यथावत् करिष्यसि। उत्पाट्य वा ते हृदयम्। भक्षयिष्यामि मैथिली। यदि मे व्याहृतं वाक्यम्। न यथावत् करिष्यसि। ततश्चण्डोदरी नाम। ततश्चण्डोदरी नाम। राक्षसी क्रोधमूर्छिता। राक्षसी क्रोधमूर्छिता। ततश्चण्डोदरी नाम। ततश्चण्डोदरी नाम। राक्षसी क्रोधमूर्छिता। राक्षसी क्रोधमूर्छिता। भ्रामयन्ती महच्छूलम्। भ्रामयन्ती महच्छूलम्। इदं वचनमब्रवीत्। इदं वचनमब्रवीत्। भ्रामयन्ती महच्छूलम्। भ्रामयन्ती महच्छूलम्। इदं वचनमब्रवीत्। इदं वचनमब्रवीत्। ततश्चण्डोदरी नाम राक्षसी क्रोधमूर्छिता। भ्रामयन्ती महच्छूलम्। इदं वचनमब्रवीत्। इमां हरिणलोलाक्षीं। इमां हरिणलोलाक्षीं। त्रासोत्कम्पिपयोधरां। त्रासोत्कम्पिपयोधरां। इमां हरिणलोलाक्षीं। इमां हरिणलोलाक्षीं। त्रासोत्कम्पिपयोधरां। त्रासोत्कम्पिपयोधरां। रावणेन हृतां दृष्ट्वा। रावणेन हृतां दृष्ट्वा। दौहृदो मे महानभूत्। दौहृदो मे महानभूत्। रावणेन हृतां दृष्ट्वा। रावणेन हृतां दृष्ट्वा। दौहृदो मे महानभूत्। दौहृदो मे महानभूत्। इमां हरिणलोलाक्षीं त्रासोत्कम्पिपयोधरां। रावणेन हृतां दृष्ट्वा। दौहृदो मे महानभूत्। यकृत्प्लीहमथोत्पीडम्। यकृत्प्लीहमथोत्पीडम्। हृदयं च सबन्धनम्। हृदयं च सबन्धनम्। यकृत्प्लीहमथोत्पीडम्। यकृत्प्लीहमथोत्पीडम्। हृदयं च सबन्धनम्। हृदयं च सबन्धनम्। आन्त्राण्यपि तथा शीर्षम्। आन्त्राण्यपि तथा शीर्षम्। खादेयमिति मे मतिः। खादेयमिति मे मतिः। आन्त्राण्यपि तथा शीर्षम्। आन्त्राण्यपि तथा शीर्षम्। खादेयमिति मे मतिः। खादेयमिति मे मतिः। यकृत्प्लीहमथोत्पीडम् हृदयं च सबन्धनम्। आन्त्राण्यपि तथा शीर्षम् खादेयमिति मे मतिः। ततस्तु प्रघसा नाम। ततस्तु प्रघसा नाम। राक्षसी वाक्यमब्रवीत्। राक्षसी वाक्यमब्रवीत्। ततस्तु प्रघसा नाम। ततस्तु प्रघसा नाम। राक्षसी वाक्यमब्रवीत्। राक्षसी वाक्यमब्रवीत्। कण्ठमस्या नृशंसायाः। कण्ठमस्या नृशंसायाः। पीडयाम किमास्यते। पीडयाम किमास्यते। कण्ठमस्या नृशंसायाः। कण्ठमस्या नृशंसायाः। पीडयाम किमास्यते। पीडयाम किमास्यते। ततस्तु प्रघसा नाम राक्षसी वाक्यमब्रवीत्। कण्ठमस्या नृशंसायाः पीडयाम किमास्यते। निवेद्यतां ततो राज्ञे। निवेद्यतां ततो राज्ञे। मानुषी सा मृतेतिह। मानुषी सा मृतेतिह। निवेद्यतां ततो राज्ञे। निवेद्यतां ततो राज्ञे। मानुषी सा मृतेतिह। मानुषी सा मृतेतिह। नात्र कश्चन सन्देहः। नात्र कश्चन सन्देहः। खादतेति स वक्ष्यति। खादतेति स वक्ष्यति। नात्र कश्चन सन्देहः। नात्र कश्चन सन्देहः। खादतेति स वक्ष्यति। खादतेति स वक्ष्यति। निवेद्यतां ततो राज्ञे मानुषी सा मृतेतिह। नात्र कश्चन सन्देहः। खादतेति स वक्ष्यति। ततस्त्वजामुखी नाम। ततस्त्वजामुखी नाम। राक्षसी वाक्यमब्रवीत्। राक्षसी वाक्यमब्रवीत्। ततस्त्वजामुखी नाम। ततस्त्वजामुखी नाम। राक्षसी वाक्यमब्रवीत्। राक्षसी वाक्यमब्रवीत्। विशस्ये मां ततः सर्वाः। विशस्ये मां ततः सर्वाः। समान् कुरुत पिण्डकान्। समान् कुरुत पिण्डकान्। विशस्ये मां ततः सर्वाः। विशस्ये मां ततः सर्वाः। समान् कुरुत पिण्डकान्। समान् कुरुत पिण्डकान्। ततस्त्वजामुखी नाम राक्षसी वाक्यमब्रवीत्। विशस्ये मां ततः सर्वाः। समान् कुरुत पिण्डकान्। विभजाम ततः सर्वा। विभजाम ततः सर्वा। विवादो मे न रोचते। विवादो मे न रोचते। विभजाम ततः सर्वा। विभजाम ततः सर्वा। विवादो मे न रोचते। विवादो मे न रोचते। पेयमानीयतां क्षिप्रम्। पेयमानीयतां क्षिप्रम्। लेह्यमुच्चावचं बहु। लेह्यमुच्चावचं बहु। पेयमानीयतां क्षिप्रम्। पेयमानीयतां क्षिप्रम्। लेह्यमुच्चावचं बहु। लेह्यमुच्चावचं बहु। विभजाम ततः सर्वा। विवादो मे न रोचते। पेयमानीयतां क्षिप्रम्। लेह्यमुच्चावचं बहु। ततः शूर्पणखा नाम। ततः शूर्पणखा नाम। राक्षसी वाक्यमब्रवीत्। राक्षसी वाक्यमब्रवीत्। ततः शूर्पणखा नाम। ततः शूर्पणखा नाम। राक्षसी वाक्यमब्रवीत्। राक्षसी वाक्यमब्रवीत्। अजामुख्याय दुक्तं हि। अजामुख्याय दुक्तं हि। तदेव मम रोचते। तदेव मम रोचते। अजामुख्याय दुक्तं हि। अजामुख्याय दुक्तं हि। तदेव मम रोचते। तदेव मम रोचते। ततः शूर्पणखा नाम राक्षसी वाक्यमब्रवीत्। अजामुख्याय दुक्तं हि तदेव मम रोचते। सुराचानीयतां क्षिप्रम्। सुराचानीयतां क्षिप्रम्। सर्वशोकविनाशिनी। सर्वशोकविनाशिनी। सुराचानीयतां क्षिप्रम्। सुराचानीयतां क्षिप्रम्। सर्वशोकविनाशिनी। सर्वशोकविनाशिनी। मानुषं मांसमास्वाद्य। मानुषं मांसमास्वाद्य। नृत्यामोथ निकुम्बिलाम्। नृत्यामोदनिकुम्बिलाम्। मानुषं मांसमास्वाद्य। मानुषं मांसमास्वाद्य। नृत्यामोथ निकुम्बिलाम्। नृत्यामोदनिकुम्बिलाम्। सुराचानीयतां क्षिप्रम् सर्वशोकविनाशिनी। मानुषं मांसमास्वाद्य नृत्यामोदनिकुम्बिलाम्। एवं संहृत्स्यमाना सा। एवं संवत्स्यमाना सा। सीता सुरसुतोपमा। सीता सुरसुतोपमा। एवं संहृत्स्यमाना सा। एवं संवत्स्यमाना सा। सीता सुरसुतोपमा। सीता सुरसुतोपमा। राक्षसीभिः सुघोराभिः। राक्षसीभिः सुघोराभिः। धैर्यमुत्सृज्य रोदिति। धैर्यमुत्सृज्य रोदिति। राक्षसीभिः सुघोराभिः। राक्षसीभिः सुघोराभिः। धैर्यमुत्सृज्य रोदिति। धैर्यमुत्सृज्य रोदिति। एवं संवत्स्यमाना सा सीता सुरसुतोपमा। राक्षसीभिः सुघोराभिः धैर्यमुत्सृज्य रोदिति। इत्यार्षे। इत्यार्षे। श्रीमद् रामायणे। श्रीमद् रामायणे। वाल्मीकीये। वाल्मीकीये। आदिकाव्ये। आदिकाव्ये। चतुर्विंशतिसहस्रिकायां। चतुर्विंशतिसहस्रिकायां। संहितायां। संहितायां। सुन्दरकाण्डे। सुन्दरकाण्डे। राक्षसी निर्भर्त्सनं नाम। राक्षसी निर्भर्त्सनं नाम। चतुर्विंशः सर्गः। चतुर्विंशः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये।